श्रीचन्द्रग्रहणदोषनिवारणस्तोत्रम्। योऽसौ वज्रधरो देव आदित्यानां प्रभुरमतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतो मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूता मग्निः पीडां व्यपोहतो यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निर्ऋतिश्चन्द्र ग्रहपीडां व्यपोहतो नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतो प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतो योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा योऽसौ वज्रधरो देव आदित्यानां प्रभुरमतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतो मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूता मग्निः पीडां व्यपोहतो यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निर्ऋतिश्चन्द्र ग्रहपीडां व्यपोहतो नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतो प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतो योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा योऽसौ वज्रधरो देव आदित्यानां प्रभुरमतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतो मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूता मग्निः पीडां व्यपोहतो यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निर्ऋतिश्चन्द्र ग्रहपीडां व्यपोहतो नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतो प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतो योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा योऽसौ वज्रधरो देव
आदित्यानां प्रभुर्मतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतो मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूता मग्निः पीडां व्यपोहतो यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निर्ऋतिश्चन्द्र ग्रहपीडां व्यपोहतो नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतो प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतो योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतो मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूता मग्निः पीडां व्यपोहतो यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निर्ऋतिश्चन्द्र ग्रहपीडां व्यपोहतो नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतो प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतो योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतो मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूता मग्निः पीडां व्यपोहतो यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निर्ऋतिश्चन्द्र ग्रहपीडां व्यपोहतो नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतो प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतो योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनश्चन्द्र
ग्रहपीडां व्यपोहतो मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूता मग्निः पीडां व्यपोहतो यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निर्ऋतिश्चन्द्र ग्रहपीडां व्यपोहतो नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतो प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतो योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतो मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूता मग्निः पीडां व्यपोहतो यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निर्ऋतिश्चन्द्र ग्रहपीडां व्यपोहतो नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतो प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतो योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतो मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूता मग्निः पीडां व्यपोहतो यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निर्ऋतिश्चन्द्र ग्रहपीडां व्यपोहतो नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतो प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतो योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतो मुखं यः सर्वदेवानां
सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूता मग्निः पीडां व्यपोहतो यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निर्ऋतिश्चन्द्र ग्रहपीडां व्यपोहतो नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतो प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतो योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतो मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूता मग्निः पीडां व्यपोहतो यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निर्ऋतिश्चन्द्र ग्रहपीडां व्यपोहतो नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतो प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतो योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतो मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूता मग्निः पीडां व्यपोहतो यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निर्ऋतिश्चन्द्र ग्रहपीडां व्यपोहतो नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतो प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतो योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतो मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूता
मग्निः पीडां व्यपोहतो यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निर्ऋतिश्चन्द्र ग्रहपीडां व्यपोहतो नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतो प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतो योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतो मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूता मग्निः पीडां व्यपोहतो यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निर्ऋतिश्चन्द्र ग्रहपीडां व्यपोहतो नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतो प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतो योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतो मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूता मग्निः पीडां व्यपोहतो यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निर्ऋतिश्चन्द्र ग्रहपीडां व्यपोहतो नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतो प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतो योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतो मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूता मग्निः पीडां व्यपोहतो यः कर्मसाक्षी लोकानां
यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निर्ऋतिश्चन्द्र ग्रहपीडां व्यपोहतो नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतो प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतो योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतो मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूता मग्निः पीडां व्यपोहतो यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निर्ऋतिश्चन्द्र ग्रहपीडां व्यपोहतो नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतो प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतो योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतो मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूता मग्निः पीडां व्यपोहतो यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निर्ऋतिश्चन्द्र ग्रहपीडां व्यपोहतो नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतो प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतो योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतो मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूता मग्निः पीडां व्यपोहतो यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां
ग्रहपीडां व्यपोहतो रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निर्ऋतिश्चन्द्र ग्रहपीडां व्यपोहतो नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतो प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतो योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतो मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूता मग्निः पीडां व्यपोहतो यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निर्ऋतिश्चन्द्र ग्रहपीडां व्यपोहतो नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतो प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतो योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा योऽसौ वज्रधरो देव आदित्यानां प्रभुर्मतः सहस्रनयनश्चन्द्र ग्रहपीडां व्यपोहतो मुखं यः सर्वदेवानां सप्तार्चिरमितद्युतिः चन्द्रोपरागसम्भूता मग्निः पीडां व्यपोहतो यः कर्मसाक्षी लोकानां यमो महिषवाहनः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो रक्षो गणाधिपः साक्षात् प्रलयानिलसन्निभः करालो निर्ऋतिश्चन्द्र ग्रहपीडां व्यपोहतो नागपाशधरो देवो नित्यं मकरवाहनः सलिलाधिपतिश्चन्द्र ग्रहपीडां व्यपोहतो प्राणरूपो हि लोकानां वायुः कृष्णमृगप्रियः चन्द्रोपरागसम्भूतां ग्रहपीडां व्यपोहतो योऽसौ निधिपतिर्देवः खड्गशूलधरो वरः चन्द्रोपरागसम्भूतं कलुषं मे व्यपोहतो योऽसौ शूलधरो रुद्रः शङ्करो वृषवाहनः चन्द्रोपरागजं दोषं विनाशयतु सर्वदा श्रीचन्द्रग्रहणदोषनिवारणस्तोत्रम् श्रीचन्द्रार्पणमस्तु। ॐ श्रीचन्द्राय नमः। ॐ श्रीसोमदेवाय नमः।